कामम् महिमानः शशन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्पूर्णपृथिवीरसाश्च विश्वकर्मणः समवद्ददाति तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेनं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतयोनि प्रजापतिश्चरति गर्भे अण्डः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनामपरिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो चारः नमो रुचाय ब्राह्मणे वृषं ब्राह्मं जनयन्तः देवाग्रे तदुब्रह्मण्यं ब्राह्मणं मनो विद्यात् तस्य देवासन्तके श्रीष्टदेवश्रीश्च पत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यासतम् इष्टं मणिजाना नमो मणिजाना सर्वं मणिजाना शीर्षं देवं विश्वाक्षं विश्वसम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणं हरिम् विश्वमेवेदं पुरुषं तद्विष्णुमुपदीपति विश्वस्यात्मेश्वरकं शाश्वतकं शिवमच्युतम् नारायणं महाज्ञेयं शिवात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्म तत्त्वं नारायण परः नारायण परो ध्यानं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते विवा अन्तर्बहिष्यत् सर्वं व्याप्य नारायण स्थितः अनन्तमव्यक्तं कविकुं समुद्रे तं विश्वसम्भवम् पद्मकोशप्रति